ताम्रशवसि वरुणा त्रिनेत्रं करा कर्णाडं मे सुगुण्डभयदा मुण्डसृजा भीषणम् वामार्गोद पराम्बुज नरशिर खड्गं च सभ्यचरे दानभीतिविमुक्तकसनिशया वन्दे सदा कान्तिकम्। ॐ श्यामकवच भैरवाच। कालीपूजा श्रुता नाथ भावश्च विविधा प्रभो। इदानीं श्रुतमिच्छामि कवचं कुर्व सूचितम्। त्वमेव शतपादा च संगता च त्वमेव हि त्वमेवं शरणं नाथ त्राहि मां दुःखसङ्कटात्। भैरवाच। रहस्यं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। श्रीजगन्मङ्गलं नाम महामन्त्रोपविग्रहं पठित्वा धारयित्वा वा त्रैलोक्यमभयक्षणात्। नारायणपूजा कृत्वा नारीभूता महेश्वरं जोगेशं क्षपमानय्य च धृत्वा च रघुवहं वरद्रूपं जघानैव रावणादिनिशाचरम्। यस्य प्रसादादीशोऽहं त्रैलोक्यविजयी प्रभो धनाधिप कुबेरोऽपि सुरेशं भूषधिपति। एवं हि सकला देव सर्वसिद्धीश्वर प्रिये श्रीजगन्मङ्गलं सस्य कवचस्य ऋषि शिव चन्दनश्च देवता च कालिका दक्षिणेरिता जगदन्मोहनं दृष्टे निग्रहे भक्तिमुक्तिषु ॐ जोषिदाकर्षणेश्चैव वेणुयोग प्रकीर्तिता। ॐ शिरो मे कारिकं पातु क्रीं करे काख्यरी परा क्रीं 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 मलाटं कारिकं खड्गधारिणी हुं हुं पातु नेत्रयुग्मं ह्रीं ह्रीं पातु श्रुति मम दक्षिणे कालिके पातु घ्राणयुग्मं महेश्वरी क्रीं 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 रसनं पातु हुं पातु कपोलकं वदनं सकलं पातु ह्रीं ह्रीं स्वाहा स्वरूपिणी। द्वाविंशतिकरी स्कन्दौ महाविद्या सुखप्रदा खड्गमुण्डधरा काली सर्वाङ्गं अभितो वपु क्रीं ह्रूं क्रीं त्रिकरी पातु चामुण्डं हृदये मम ऐं हूं ऐं ऐं स्तनदन्तं ह्रीं फट् स्वाहा ककस्थलम् अष्टाक्षरी महाविद्या भुज पातु सकीर्तिका क्रीं क्रीं हुं हुं ह्रीं ह्रीं कर पातु षडाक्षरी मम। ॐ ह्रीं ह्रीं मे स्वाहा पातु कालिका जाननी मम काली ह्रीं नाविद्यं चतुर्वर्ग फलप्रदा क्रीं नाभिमतदेशं च दक्षिणे कालिके वतु क्रीं स्वाहा पातपुष्टातु कालिका सा दशाक्षरी ह्रीं क्रीं दक्षिणकालिके ह्रूं ह्रीं पातु कटिद्वयं कालिदासाक्षरी विद्या सोहा मे मेरुजुग्मकं क्रीं ह्रूं ह्रीं पातु जागुल्फं दक्षिणे कालिके वतु क्रीं ह्रूं ह्रीं स्वाहा पातु चतुर्दशाक्षरी मम खड्गमुण्डधरा काली वरदा भयधारिणी विद्याभी सकलाभीशा सर्वाङ्गमभितो वपु। ॐ कालिकपालिनी कुल्या कुरुकुल्या विरोधिनी विप्रजिता तथा उग्रा प्रभादीप्ता घनादिश नीलाघनबलाकार च मात्रमुद्रा विचारम् एतत्सर्वाधरा मुण्डमाला विभूषिता रक्षन्तु विधिदीक्षु मं ब्रह्मि नारायणी तथा माहेश्वरीश्च चामुण्डा कुमारीश्च पराजिता वाराही नारसिंहिश्च सर्वाश्चामितभूषणा रक्षन्तु सायिदे दिक्षु विदिक्षु मं तथा तथा। इति ते कथितं दिव्यं कवचं परमाभूतं श्रीजगन्मङ्गलं नाम महामन्त्रोपविग्रहं त्रैलोक्यं कर्षणं ब्रह्म कवचं मन्त्रखोदितं गुरुपूजं विधायाथ विधिवत् प्रपठे ततः कवचं त्रिसकृत्वापि जावजीवं च जापुनः एते च तर्दमावृत्य त्रैलोक्य विजयी भवेत्। त्रैलोक्यं कवयेतव्य कवचस्य प्रसादतः महाकवि भवेत् नर्स सर्वसिद्धीश्वरो भवेत्। पुष्पाञ्जलिकायिकाय मूलेनैव पठेत् सकृत् शतवर्षसहस्राणां पूजायां फलमाप्नुयात्। भुजे लिखितं तत्स्वर्णश्चं धारयेद्यदि शिखायां दक्षिणाबाहो कण्ठे वा धारयेद्यदि। त्रैलोक्यं मोहयत् क्रोधात् त्रैलोक्यं चूर्णयत् कणात् पुत्रबन्धनवान् श्रीमन्नानविद्यानिधिर्भवेत् ब्रह्मशस्त्रादिशस्त्राणि तद्गात्रस्पर्शनात् ततः न समयन्तजा नारी बन्ध्या वा मृतपुत्रणी कण्ठे वा वामबाह्ये वा कवचस्य च धारणात् भयपत्वाजवेदवश्च भवितव्य न संशय न देयं परशिष्येभ्यः वक्तव्य विशेषतः शिष्येभ्यः भक्तियुक्तेभ्यः चन्यार्थामृतमाप्नुयात्। स्पर्धमूर्धय कमला वाग्देवी मन्दिरमुखे पौत्रान्तसज्जमास्तायं निवसत्यावनिस्थितम् इदं कवचमज्ञत्वा जो जपेत्काली दक्षिणं शतलक्ष प्रजापति तस्य विद्या न सिद्ध्यति सहस्रघातमाप्नोति सचिरोऽमृतमाप्नुयात् इति भैरवतन्त्रे भैरवरूपसंवादे कालिकल्पे सर्वकवचं।